श्रीर्मा देवीर्जुषतां स्वास्मितां हिरण्यप्राकारामार्धान् ज्वलन्तीं तृप्तां तर्पयन्तीं स्थितां भस्मवर्णां त्वामिह बह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां पद्मनेवीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्यतां स्वाहामुने आदित्यवर्णे तपसोऽपि जातो वनस्पतिस्तव वृक्षोदबिल्वः फलानि तपसानि दन्तुमायान्तरायाश्च बाह्या अलक्ष्मी उपैतु मां देवजगः कीर्तिश्च मणिना सह आविर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलान् ज्येष्ठ अलक्ष्मीर्नाशयाम्यहम् समृद्धिं च सर्वान् निर्नदमे गृहात् गन्धद्वारां दुरादर्शान् नित्यपुष्टाङ्करीषणीं सर्वभूतानां